चतुश्चत्वारिंशः सर्गः मारीचवञ्चन। तथा तु तं समादिश्य भ्रातरं रघुनन्दनः बबन्धा सिंहतेजा जाम्बूनदमयत्सुरं तत्रस्य वनतं चापमादायात्मविभूषणम् आबध्य च कलापौ द्वौ जगामेद विक्रमः तं वञ्चयानौ राजेन्द्रमापतन्तं निरीक्ष्य वै बभूवान्तर्हितस्त्रासात् पुनः सन्दर्शनोऽभवत् बद्धासिर्धनुरादाय प्रदुद्रावयतो मृगः तं स्म पश्यति रूपेण द्योतमानमिवाग्रतः अवेक्ष्यावेक्ष्य धावन्तं धनुष्पाणिं महावने अतिवृत्तमिषोः पाताल्लोभयानं कदाचन शङ्कितन्तो समुद्भ्रान्तमुत्पतन्तमिवाम्बरे दृश्यमानमदृश्यञ्च वनोद्देशेषु केषुचित् छिन्नाभ्रैरिव संवीतं शारदं चन्द्रमण्डलं मुहूर्तादेव ददृशे मुहुर्दूरात् प्रकाशते दर्शनादेवं सोपाकर्षत राघवं सदूरमाश्रमस्यास्य मारीचो मृगताङ्गतः आसीत् क्रुद्धस्तु काकुत्स्थो विवशस्तेन मोहितः अथावतस्थे सम्भ्रान्तच्छायामाश्रित्य शाद्वले स तन्मुन्मादयामास मृगरूपो निशाचरः मृगैः परिवृतो वन्यैरदूरात् प्रत्यदृश्यत ग्रहीतुकामं दृष्ट्वैनं पुनरेवाभ्यधावत तत्क्षणादेव सन्त्रासात् पुनरन्तर्हितोऽभवत् पुनरेव ततो दूराद् वृक्षषण्डाद्विनिसृतं दृष्ट्वा रामो महातेजास्तं हन्तुं कृतनिश्चयः भूयस्तो शारमुद्धृत्य कुपितस्तत्र राघवः सूर्यरश्मिप्रतीकाशं ज्वलन्तमरिमर्दनः सन्धाय सुदृढे चापे विकृष्य बलवद्वली तमेव मृगमुद्दिश्य श्वसन्तमिव पन्नगं ममोच ज्वलितं दीप्तमस्त्रं ब्रह्मविनिर्मितं शरीरं मृगरूपस्य विनिर्भिद्य शरोत्तमः मारीचस्यैव हृदयं बिभेदा शनिसन्निभः तालमात्रमथोप्लुत्य न्यपतत्स शरातुरः विनदन् भैरवन्नादं धरण्यामल्पजीवितः म्रियमाणस्तु मारीचो जहौ तां कृत्रिमां तनुं स्मृत्वा तद्वचनं रक्षो दध्यौ केन तु लक्ष्मणम् इह प्रस्थापयेत्सीता शून्यतां रावणो हरेत् स प्राप्तकालमाज्ञाय चकार च ततस्वरं सदृशं राघवस्यैव हासीते लक्ष्मणेति च तेन मर्मणि निर्विद्धः शरेणानुपमेन च मृगरूपं तु तत्यक्त्वा राक्षसं रूपमास्थितः चक्रे स सुमहाकायो मारीचो जीवितन्त्यजन् ततो विचित्रकेयूरः सर्वाभरणभूषितः हेममाली महादंष्ट्रो राक्षसो भूच्छराहतः तन्दृष्ट्वा पतितं भूमौ राक्षसं घोरदर्शनं रामो रुधिरसिक्ताङ्गं वेष्टमानं महीतले जगाम मनसा सीतां लक्ष्मणस्य वचः स्मरन् मारीचस्यैव मायैषा पूर्वोक्तं लक्ष्मणेन तो तत्तथा ह्यभवच्चाद्य मारीचोऽयं मया हतः हासीते लक्ष्मणेत्येवमाकृष्य च महास्वनं ममार राक्षसस्सोऽयं श्रुत्वा सीता कथं भवेत् लक्ष्मणश्च महाबाहुः कामवस्थां गमिष्यति इति सञ्चिन्त्य धर्मात्मा रामो हृष्टतनूरुहः तत्र रामं भयं तीव्रमाविवेश विषादजं राक्षसं मृगरूपं तं हत्वा श्रुत्वा च तत्स्वरं निहत्य प्रषितं चान्यं मां समादाय राघवः त्वरमाणो जनस्थानं ससाराभिमुखस्तदा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अरण्यकाण्डे मारीचवञ्चना नाम चतुश्चत्वारिंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।